श्रीगणेशलक्ष्मीस्तोत्रम्। श्रीमहालक्ष्मीरुवाच। नमो महाधरायैव नानालीलाधराय ते सदा स्वानन्दसंस्थाय भक्तिगम्याय वै नमः। अनन्ताननदेहाय ह्यनन्तविभवाय ते अनन्तहस्तपादाय सदानन्दाय वै नमः। चराचरमयायैव चराचरविवर्जिता योगशान्तिप्रदात्रे ते सदा योगस्वरूपिणे। अनादाये गणेशाय आदिमध्यान्तस्वरूपिणे आदिमध्यान्तहीनाय विघ्नेशाय नमो नमः। सर्वातिपूज्यकायैव सर्वपूज्याय ते नमः। सर्वेषां कारणायैव ज्येष्ठराजाय ते नमः। विनायकाय सर्वेषां नायकाय विशेषतः ढुण्ढिराजाय हेरम्ब भक्तेशाय नमो नमः। सृष्टिकर्ते सृष्टिहर्ते पालकाय नमो नमः। त्रिभिर्हीनाय देवेश गुणेशाय नमो नमः। कर्मणां फलदात्रे च कर्मणां चालकाय ते कर्मा कर्मादिहीनाय लम्बोदर नमोऽस्तु ते। योगेशाय च योगेभ्यो योगदाय गजानना सदा शान्तिघनायैव ब्रह्मभूताय ते नमः। किं स्तौमि गणनाथं त्वां शतां ब्रह्मपतिं प्रभो। अतश्च प्रणमामि त्वां येन तुष्टो भव प्रभो। धन्याहं कृतकृत्याहं सफलो मे भवोद्भवात्। धन्यो मे जनको नाथ यया दृष्टो गजाननः। एवं स्तुतवती सा तं भक्तियुक्तेन चेतसा शास्त्रयुक्ता बभूवाथ बाष्पकण्ठा युधिष्ठिरा। तामुवाच गणाधीशो वरं वृणु यथेप्सितं दास्यामि चे महालक्ष्मी भक्तिभावेन तोषितः। गजानन उवाच। त्वया कृतं च मे स्तोत्रं भुक्तिमुक्तिप्रदं भवेत्। पठतां शृण्वतां देवी नानाकार्यकरं तथा पुत्रपौत्रादिकं सर्वं लभते स्तोत्रपाठतः। धनधान्यादिसम्भूतं सुखं विन्दति मानवः। श्रीसिद्धिलक्ष्मी स्तोत्रम्। ॐ अस्य श्री सिद्धिलक्ष्मी स्तोत्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः सिद्धिलक्ष्मीर्देवता मम समस्त दुःखक्लेश पीडा दारिद्र्यविनाशार्थं सर्वलक्ष्मी प्रसन्नकरणार्थं महाकाली महालक्ष्मी महासरस्वती देवता प्रीत्यर्थं च सिद्धिलक्ष्मी स्तोत्रजपे विनियोगः। ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखां त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजः पुञ्जधरां श्रेष्ठां ध्यायेत् बालकुमारिकाम्। ओंकारलक्ष्मीरूपेण विष्णुर्हृदयमव्ययं विष्णुमानन्दमध्यस्थं ह्रींकारबीजरूपिणी। ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी। ॐ श्रीं दैत्यभक्षरदां शक्तिमालिनी शत्रुमर्दनी तेजः प्रकाशनी देवी वरदा शुभकारिणी। ब्राह्मी च वैष्णवी भद्रा कालिका रक्तसाम्भवी। आकारब्रह्मरूपेण ओंकारं विष्णुमव्ययम्। सिद्धिलक्ष्मी परालक्ष्मी लक्षलक्ष्मी नमोऽस्तु ते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपव्यवस्थितम्। ओंकारपरमानन्दं क्रियते सुखसम्पदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। प्रथमे त्र्यम्बका गौरी, द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता, चतुर्थे सुरसुन्दरी, पञ्चमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा, अष्टमे वरदायिनी, नवमे खड्गत्रिशूला, दशमे देवदेवता, एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्मिका। एतत् स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः। सर्वोपद्रवमुक्तास्ते नात्र कार्या विचारणा। एकमासं द्विमासं वा त्रिमासं च चतुर्थकं पञ्चमासं च षण्मासं त्रिकालं यः पठेन्नरः। ब्राह्मणाः क्लेशतो दुःख दरिद्रा भयपीडिताः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः। अलक्ष्मीर्लभते लक्ष्मी अपुत्रः पुत्रमुत्तमं धनं यशस्यमायुष्यं वहिनी चौरभयेषु च। शाकनीभूतवेताल सर्वव्याधिनिपातके राजद्वारे महाघोरे संग्रामे रिपुसङ्कटे सभास्थाने शमशाने च कारागेहारिबन्धने अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपेन्नरः। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणं स्तुवन्ति ब्राह्मणा नित्यं दारिद्र्यं न च वर्धते। या श्रीः पद्मवने कदम्बशिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च युगले यज्ञे च यूपस्थिते शङ्खे देवकुले नरेन्द्रभवने गङ्गातटे गोकुले सा श्रीस्तिष्ठतु सर्वदा मम गृहे भूयात् सदा निश्चला। श्रीधनलक्ष्मी स्तोत्रम्। श्रीधनदा उवाच। देवी देवीमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। श्रीदेव्योवाच। ब्रूहि वल्लभ साधूनां दरिद्राणां कुटुम्बिनां दरिद्रधनलोपाय मञ्जसैव धनप्रदम्। श्रीशिव उवाच। पूजयन् पार्वती वाक्यमिदमाह महेश्वरा उचितं जगदम्बासि तव भूतानुकम्पया ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्षेऽहं स्तोत्रमुत्तमम्। धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्तिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता। भूभवांस भवां भूते भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं। धर्मदे धनदे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहम्। धरामरप्रिये पुण्ये धन्ये धनदपूजिते। सुधनं धार्मिकं देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी शखमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायके दिव्याम्बरधरे दिव्ये दिव्यमालोपशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरश्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चीरकचमूचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते हासावलोकनैर्दिव्यैर्भक्तचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने क्वणतकङ्कणमञ्जीरे लसलीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माद्धारे धरालये प्रयच्छ यजमानाय धनं धर्मेकसाधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुणागारे प्रार्थितं कुरु मे शुभे। वसुधे वसुधारूपे वसुवासव वन्दिते धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यै ब्राह्मणै पूज्यै पार्वती शिवशङ्करे स्तोत्रं दरिद्रता व्याधि शमनं सुधनप्रदं श्रीकरे शङ्करे श्रीदे प्रसीदमय किङ्करे पार्वतीश प्रसादेन सुरेश किङ्करेदितं श्रद्धया ये पठिष्यन्ति पाठिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः। नमो महाधरायैव नानालीलाधराय ते सदा स्वानन्दसस्थाय भक्तिगम्याय वै नमः। अनन्ताननदेहाय ह्यनन्तविभवाय ते अनन्तहस्तपादाय सदानन्दाय वै नमः। चराचरमयायैव चराचरविवर्जिता योगशान्तिप्रदात्रे ते सदा योगस्वरूपिणे अनादाय गणेशाय आदिमध्यान्तस्वरूपिणे आदिमध्यान्तहीनाय विघ्नेशाय नमो नमः। सर्वातिपूज्यकायैव सर्वपूज्याय ते नमः। सर्वेषां कारणायैव ज्येष्ठराजाय ते नमः। विनायकाय सर्वेषां नायकाय विशेषतः ढुण्ढिराजाय हेरम्ब भक्तेशाय नमो नमः। सृष्टिकर्ते सृष्टिहर्ते पालकाय नमो नमः। त्रिभिर्हीनाय देवेश गुणेशाय नमो नमः। कर्मणां फलदात्रे च कर्मणां चालकाय ते कर्मा कर्मादिहीनाय लम्बोदर नमोऽस्तु ते। योगेशाय च योगेभ्यो योगदाय गजानना सदा शान्तिघनायैव ब्रह्मभूताय ते नमः। किं स्तौमि गणनाथं त्वां शतां ब्रह्मपतिं प्रभो अतश्च प्रणमामि त्वां येन तुष्टो भव प्रभो। धन्याहं कृतकृत्याहं सफलो मे भवोद्भवात् धन्यो मे जनको नाथ यया दृष्टो गजाननः। एवं स्तुतवती सा तं भक्तियुक्तेन चेतसा शास्त्रयुक्ता बभूवाथ बाष्पकण्ठा युधिष्ठिरा। तामुवाच गणाधीशो वरं वृणु यथेप्सितं दास्यामि चे महालक्ष्मी भक्तिभावेन तोषितः। गजानन उवाच त्वया कृतं च मे स्तोत्रं। भुक्तिमुक्तिप्रदं भवेत्। पठतां शृण्वतां देवी नानाकार्यकरं तथा पुत्रपौत्रादिकं सर्वं लभते स्तोत्रपाठतः। धनधान्यादिसम्भूतं सुखं विन्दति मानवः। श्री सिद्धिलक्ष्मी स्तोत्रम्। ॐ अस्य श्री सिद्धिलक्ष्मी स्तोत्रस्य हिरण्यगर्भ ऋषिः, अनुष्टुप् छन्दः, सिद्धिलक्ष्मीर्देवता, मम समस्त दुःखक्लेशपीडा दारिद्र्यविनाशार्थं सर्वलक्ष्मी प्रसन्नकरणार्थं महाकाली महालक्ष्मी महासरस्वती देवता प्रीत्यर्थं च सिद्धिलक्ष्मी स्तोत्रजपे विनियोगः। ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखां त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजः पुञ्जधरां श्रेष्ठां ध्यायेत् बालकुमारिकाम्। ओङ्कारलक्ष्मीरूपेण विष्णुर्हृदयमव्ययं विष्णुमानन्दमध्यस्थं ह्रीङ्कारबीजरूपिणी। ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी। ॐ श्रीं दैत्यभक्षरदां शक्तिमालिनी शत्रुमर्दनी तेजः प्रकाशनी देवी वरदा शुभकारिणी। ब्राह्मी च वैष्णवी भद्रा कालिका रक्तशाम्भवी। आकार ब्रह्मरूपेण ओंकारं विष्णुमव्ययं सिद्धिलक्ष्मी परालक्ष्मी लक्षलक्ष्मी नमोऽस्तु ते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपव्यवस्थितम्। ओंकारपरमानन्दं क्रियते सुखसम्पदा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। प्रथमे त्र्यम्बका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुन्दरी पञ्चमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा अष्टमे वरदायिनी नवमे खड्गत्रिशूला दशमे देवदेवता एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्मिका। एतत् स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः सर्वोपद्रवमुक्तास्ते नात्र कार्या विचारणा। एकमासं द्विमासं वा त्रिमासं च चतुर्थकं पञ्चमासं च षण्मासं त्रिकालं यः पठेन्नरः। ब्राह्मणाः क्लेशतो दुःख दरिद्रा भयपीडिताः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः। अलक्ष्मीर्लभते लक्ष्मी अपुत्रः पुत्रमुत्तमं धनं यशस्यमायुष्यं वहिनी चौरभयेषु च शाकनी भूतवेताल सर्वव्याधिनिपातके राजद्वारे महाघोरे संग्रामे रिपुसङ्कटे सभास्थाने शमशाने च कारागेहारिबन्धने अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपेन्नरः। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणं स्तुवन्ति ब्राह्मणा नित्यं दारिद्र्यं न च वर्धते। या श्रीः पद्मा। या श्रीः पद्मवने कदम्बशिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च युगले यज्ञे च यूपस्थिते शङ्खे देवकुले नरेन्द्रभवने गङ्गातटे गोकुले सा श्रीस्तिष्ठतु सर्वदा मम गृहे भूयात् सदा निश्चला। श्रीधनलक्ष्मी स्तोत्रम्। श्रीधनदा उवाच। देवी देवीमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। श्रीदेव्योवाच। ब्रूहि वल्लभ साधूनां दरिद्राणां कुटुम्बिनां दरिद्रधनलोपाया मञ्जसैव धनप्रदम्। श्रीशिव उवाच। पूजयन् पार्वती वाक्यमिदमाह महेश्वरा उचितं जगदम्बाशी तव भूतानुकम्पया ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्षेऽहं स्तोत्रमुत्तमम्। धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्तिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता। भूभवांस भवां भूते भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं। धर्मदे धनदे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहम्। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिकं देहि यजमानाय सत्वरम्। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखि शखमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायके दिव्याम्बरधरे दिव्ये दिव्यमालोपशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरश्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चीरकचमूचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते हासावलोकनैर्दिव्यैर्भक्तचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने क्वणतकङ्कणमञ्जीरे लसलीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माद्धारे धरालये प्रयच्छ यजमानाय धनं धर्मेकसाधनं। मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुणागारे प्रार्थितं कुरु मे शुभे। वसुधे वसुधारूपे वसुवासव वन्दिते धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यै ब्राह्मणै पूज्यै पार्वती शिवशङ्करे स्तोत्रं दरिद्रता व्याधि शमनं सुधनप्रदं। श्रीकरे शङ्करे श्रीदे प्रसीदमय किङ्करे पार्वतीश प्रसादेन सुरेश किङ्करेदितं। श्रद्धया ये पठिष्यन्ति पाठिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं। धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः। नमो महाधरायैव नानालीलाधराय ते सदा स्वानन्दसस्थाय भक्तिगम्याय वै नमः। अनन्ताननदेहाय ह्यनन्तविभवाय ते अनन्तहस्तपादाय सदानन्दाय वै नमः। चराचरमयायैव चराचरविवर्जिता योगशान्तिप्रदात्रेति सदा योगस्वरूपिणे अनादाय गणेशाय आदिमध्यान्तस्वरूपिणे आदिमध्यान्तहीनाय विघ्नेशाय नमो नमः। सर्वातिपूज्यकायैव सर्वपूज्याय ते नमः। सर्वेषां कारणायैव ज्येष्ठराजाय ते नमः। विनायकाय सर्वेषां नायकाय विशेषतः ढुण्ढिराजाय हेरम्ब भक्तेशाय नमो नमः। सृष्टिकर्ते सृष्टिहर्ते पालकाय नमो नमः। त्रिभिर्हीनाय देवेश गुणेशाय नमो नमः। कर्मणां फलदात्रे च कर्मणां चालकाय ते कर्माकर्मादिहीनाय लम्बोदर नमोऽस्तु ते। योगेशाय च योगेभ्यो योगदाय गजानना सदा शान्तिघनायैव ब्रह्मभूताय ते नमः। किं स्तौमि गणनाथं त्वां शतां ब्रह्मपतिं प्रभो। अतश्च प्रणमामि त्वां येन तुष्टो भव प्रभो। धन्याहं कृतकृत्याहं सफलो मे भवोद्भवात्। धन्यो मे जनको नाथ यया दृष्टो गजाननः। एवं स्तुतवती सा तं भक्तियुक्तेन चेतसा शास्त्रयुक्ता बभूवाथ बाष्पकण्ठा युधिष्ठिरा। तामुवाच गणाधीशो वरं वृणु यथेप्सितं दास्यामि चे महालक्ष्मी भक्तिभावेन तोषितः। गजानन उवाच त्वया कृतं च मे स्तोत्रं भुक्तिमुक्तिप्रदं भवेत्। पठतां शृण्वतां देवी नानाकार्यकरं तथा पुत्रपौत्रादिकं सर्वं लभते स्तोत्रपाठतः। धनधान्यादिसम्भूतं सुखं विन्दति मानवः। श्री सिद्धिलक्ष्मी स्तोत्रम्। ॐ अस्य श्री सिद्धिलक्ष्मी स्तोत्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः सिद्धिलक्ष्मीर्देवता मम समस्त दुःखक्लेशपीडा दारिद्र्यविनाशार्थं सर्वलक्ष्मी प्रसन्नकरणार्थं महाकाली महालक्ष्मी महासरस्वती देवता प्रीत्यर्थं च सिद्धिलक्ष्मी स्तोत्रजपे विनियोगः। ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखां त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजः पुञ्जधरां श्रेष्ठां ध्यायेत् बालकुमारिकाम्। ओंकारलक्ष्मीरूपेण विष्णुर्हृदयमव्ययं विष्णुमानन्दमध्यस्थं ह्रींकारबीजरूपिणी। ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी। ॐ श्रीं दैत्यभक्षरदां शक्तिमालिनी शत्रुमर्दनी तेजः प्रकाशनी देवी वरदा शुभकारिणी। ब्राह्मी च वैष्णवी भद्रा कालिका रक्तशाम्भवी। आकार ब्रह्मरूपेण ओंकारं विष्णुमव्ययं सिद्धिलक्ष्मी परालक्ष्मी लक्षलक्ष्मी नमोऽस्तु ते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपव्यवस्थितम्। ओंकारपरमानन्दं। क्रियते सुखसम्पदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। प्रथमे त्र्यम्बका गौरी, द्वितीये वैष्णवी तथा, तृतीये कमला प्रोक्ता, चतुर्थे सुरसुन्दरी, पञ्चमे विष्णुपत्नी च, षष्ठे च वैष्णवी तथा, सप्तमे च वरारोहा, अष्टमे वरदायिनी, नवमे खड्गत्रिशूला, दशमे देवदेवता, एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्मिका। एतत् स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः। सर्वोपद्रवमुक्तास्ते नात्र कार्या विचारणा। एकमासं द्विमासं वा त्रिमासं च चतुर्थकं, पञ्चमासं च षण्मासं त्रिकालं यः पठेन्नरः। ब्राह्मणाः क्लेशतो दुःख दरिद्रा भयपीडिताः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः। अलक्ष्मीर्लभते लक्ष्मी, अपुत्रः पुत्रमुत्तमं, धनं यशस्यमायुष्यं वहिनी चौरभयेषु च। शाकनी भूतवेताल सर्वव्याधिनिपातके, राजद्वारे महाघोरे संग्रामे रिपुसङ्कटे, सभास्थाने शमशाने च कारागेहारिबन्धने, अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपेन्नरः। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणं, स्तुवन्ति ब्राह्मणा नित्यं दारिद्र्यं न च वर्धते। या श्रीः पद्मवने कदम्बशिखरे राजगृहे कुञ्जरे, श्वेते चाश्वयुते वृषे च युगले यज्ञे च यूपस्थिते, शङ्खे देवकुले नरेन्द्रभवने गङ्गातटे गोकुले, सा श्रीस्तिष्ठतु सर्वदा मम गृहे भूयात् सदा निश्चला। श्रीधनलक्ष्मी स्तोत्रम्। श्रीधनदा उवाच। देवी देवीमुपागम्य नीलकण्ठं मम प्रियं, कृपया पार्वती प्राह शङ्करं करुणाकरं। श्रीदेव्योवाच। ब्रूहि वल्लभ साधूनां दरिद्राणां कुटुम्बिनां, दरिद्रधनलोपाया मञ्जसैव धनप्रदम्। श्रीशिव उवाच। पूजयन् पार्वती वाक्यमिदमाह महेश्वरा, उचितं जगदम्बासि तव भूतानुकम्पया। ससीतं सानुजं रामं साञ्जनेयं सहानुगं, प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमम्। धनदं श्रद्धानानां सद्यः सुलभकारकं, योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्तिकोत्तमैः, धनलाभो भवेदाशु नाशमेति दरिद्रता। भूभवांस भवां भूत्यै भक्तिकल्पलतां शुभां, प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं। धर्मदे धनदे देवी दानशीले दयाकरे, त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहम्। धरामरप्रिये पुण्ये धन्ये धनदपूजिते, सुधनं धार्मिकं देहि यजमानाय सत्वरम्। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये, शिखी शखमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके, दिव्याम्बरधरे दिव्ये दिव्यमालोपशोभिते। समस्त गुण संपन्ने सर्वलक्षण लक्षिते। शरश्चंद्रमुखे नीले नील नीरजलोचने। चञ्चीरकचमूचारु श्रीहारकुटिलालके। मत्ते भगवती मातः कलकण्ठरवामृते। हासावलोकनैर्दिव्यैर्भक्तचिन्तापहारिके। रूपलावण्यतारुण्य कारुण्यगुणभाजने। क्वणतकङ्कणमञ्जीरे लसलीलाकराम्बुजे। रुद्रप्रकाशिते तत्त्वे धर्माद्धारे धरालये। प्रयच्छ यजमानाय धनं धर्मेकसाधनं। मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके। कृपया करुणागारे प्रार्थितं कुरु मे शुभे। वसुधे वसुधारूपे वसुवासव वन्दिते। धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यै ब्राह्मणै पूज्यै पार्वती शिवशङ्करे। स्तोत्रं दरिद्रता व्याधि शमनं सुधनप्रदं। श्रीकरे शङ्करे श्रीदे प्रसीदमय किङ्करे। पार्वतीश प्रसादेन सुरेश किङ्करेदितं। श्रद्धया ये पठिष्यन्ति पाठिष्यन्ति भक्तितः। सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं। धनदाय नमस्तुभ्यं निधिपद्माधिपाय च। भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः। नमो महाधरायैव नानालीलाधराय ते। सदा स्वानन्दसस्थाय भक्तिगम्याय वै नमः। अनन्ताननदेहाय ह्यनन्तविभवाय ते। अनन्तहस्तपादाय सदानन्दाय वै नमः। चराचरमयायैव चराचरविवर्जिता। योगशान्तिप्रदात्रे ते सदा योगस्वरूपिणे। अनादाये गणेशाय आदिमध्यान्तस्वरूपिणे। आदिमध्यान्तहीनाय विघ्नेशाय नमो नमः। सर्वातिपूज्यकायैव सर्वपूज्याय ते नमः। सर्वेषां कारणायैव ज्येष्ठराजाय ते नमः। विनायकाय सर्वेषां नायकाय विशेषतः। ढुण्ढिराजाय हेरम्ब भक्तेशाय नमो नमः। सृष्टिकर्ते सृष्टिहर्ते पालकाय नमो नमः। त्रिभिर्हीनाय देवेश गुणेशाय नमो नमः। कर्मणां फलदात्रे च कर्मणां चालकाय ते। कर्मा कर्मादिहीनाय लम्बोदर नमोऽस्तु ते। योगेशाय च योगेभ्यो योगदाय गजानना। सदा शान्तिघनायैव ब्रह्मभूताय ते नमः। किं स्तौमि गणनाथं त्वां सतां ब्रह्मपतिं प्रभो। अतश्च प्रणमामि त्वां येन तुष्टो भव प्रभो। धन्याहं कृतकृत्याहं सफलो मे भवोद्भवात्। धन्यो मे जनको नाथ यया दृष्टो गजाननः। एवं स्तुतवती सा तं भक्तियुक्तेन चेतसा। शास्त्रयुक्ता बभूवाथ बाष्पकण्ठा युधिष्ठिरा। तामुवाच गणाधीशो वरं वृणु यथेप्सितं। दास्यामि चे महालक्ष्मि भक्तिभावेन तोषितः। गजानन उवाच त्वया कृतं च मे स्तोत्रं भुक्तिमुक्तिप्रदं भवेत्। पठतां शृण्वतां देवी नानाकार्यकरं तथा। पुत्रपौत्रादिकं सर्वं लभते स्तोत्रपाठतः। धनधान्यादिसम्भूतं सुखं विन्दति मानवः। श्री सिद्धिलक्ष्मी स्तोत्रम्। ॐ अस्य श्री सिद्धिलक्ष्मीस्तोत्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः सिद्धिलक्ष्मीर्देवता मम समस्त दुःखक्लेशपीडा दारिद्र्यविनाशार्थं सर्वलक्ष्मी प्रसन्नकरणार्थं महाकाली महालक्ष्मी महासरस्वती देवता प्रीत्यर्थं च सिद्धिलक्ष्मी स्तोत्रजपे विनियोगः। ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखां त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजः पुञ्जधरां श्रेष्ठां ध्यायेत् बालकुमारिकाम्। ओंकारलक्ष्मीरूपेण विष्णुर्हृदयमव्ययं विष्णुमानन्दमध्यस्थं ह्रींकारबीजरूपिणी। ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी। ॐ श्रीं दैत्यभक्षरदां शक्तिमालिनी शत्रुमर्दनी तेजः प्रकाशनी देवी वरदा शुभकारिणी। ब्राह्मी च वैष्णवी भद्रा कालिका रक्तसाम्भवी। आकार ब्रह्मरूपेण ओंकारं विष्णुमव्ययं सिद्धिलक्ष्मी परालक्ष्मी लक्षलक्ष्मी नमोस्तुते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपव्यवस्थितं ओंकारपरमानन्दं क्रियते सुखसंपदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। प्रथमे त्र्यम्बका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुन्दरी पंचमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा अष्टमे वरदायिनी नवमे खड्गत्रिशूला दशमे देवदेवता एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्मिका। एतत् स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः सर्वोपद्रवमुक्तास्ते नात्र कार्या विचारणा। एकमासं द्विमासं वा त्रिमासं च चतुर्थकं पञ्चमासं च षण्मासं त्रिकालं यः पठेन्नरः। ब्राह्मणाः क्लेशतो दुःख दरिद्रा भयपीडिताः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः। अलक्ष्मीर्लभते लक्ष्मी अपुत्रः पुत्रमुत्तमं धनं यशस्यमायुष्यं वहिनी चौरभयेषु च शाकनी भूतवेताल सर्वव्याधिनिपातके राजद्वारे महाघोरे संग्रामे रिपुसंकटे सभास्थाने शमशाने च कारागे हारिबन्धने अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपेन्नरः। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणं स्तुवन्ति ब्राह्मणा नित्यं दारिद्र्यं न च वर्धते। या श्रीः पद्मवने कदम्बशिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च युगले यज्ञे च यूपस्थिते शङ्खे देवकुले नरेन्द्रभवने गङ्गातटे गोकुले सा श्रीस्तिष्ठतु सर्वदा मम गृहे। भूयात् सदा निश्चला। श्री धनलक्ष्मी स्तोत्रम्। श्री धनदा उवाच। देवी देवीमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। श्रीदेव्योवाच। ब्रूहि वल्लभ साधूनां दरिद्राणां कुटुम्बिनां दरिद्रधनलोपाय मञ्जसैव धनप्रदम्। श्रीशिव उवाच। पूजयन् पार्वती वाक्यमिदमाह महेश्वरा उचितं जगदम्बाशी तव भूतानुकम्पया ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्षेऽहं स्तोत्रमुत्तमम्। धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्तिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता। भूभवान् स भवां भूते भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं। धर्मदे धनदे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहम्। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिकं देहि यजमानाय सत्वरम्। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी शखमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायके दिव्याम्बरधरे दिव्ये दिव्यमालोपशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरश्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चीरकचमूचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते हासावलोकनैर्दिव्यैर्भक्तचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने क्वणतकङ्कणमञ्जीरे लसलीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माद्धारे धरालये प्रयच्छ यजमानाय धनं धर्मेकसाधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुणागारे प्रार्थितं कुरु मे शुभे। वसुधे वसुधारूपे वसुवासव वन्दिते धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यै ब्राह्मणै पूज्यै पार्वती शिवशङ्करे स्तोत्रं दरिद्रता व्याधि शमनं सुधनप्रदं। श्रीकरे शङ्करे श्रीदे प्रसीदमय किङ्करे पार्वतीश प्रसादेन सुरेश किङ्करेदितं श्रद्धया ये पठिष्यन्ति पाठिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं। धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः। नमो महाधरायैव नानालीलाधराय ते सदा स्वानन्दसस्थाय भक्तिगम्याय वै नमः। अनन्ताननदेहाय ह्यनन्तविभवाय ते अनन्तहस्तपादाय सदानन्दाय वै नमः। चराचरमयायैव चराचरविवर्जिता योगशान्तिप्रदात्रे ते सदा योगस्वरूपिणे। अनादाये गणेशाय आदिमध्यान्तस्वरूपिणे आदिमध्यान्तहीनाय विघ्नेशाय नमो नमः। सर्वातिपूज्यकायैव। सर्वपूज्याय ते नमः। सर्वेषां कारणायैव ज्येष्ठराजाय ते नमः। विनायकाय सर्वेषां नायकाय विशेषतः। ढुण्ढिराजाय हेरम्ब भक्तेशाय नमो नमः। सृष्टिकर्ते सृष्टिहर्ते पालकाय नमो नमः। त्रिभिर्हीनाय देवेश गुणेशाय नमो नमः। कर्मणां फलदात्रे च कर्मणां चालकाय ते। कर्मा कर्मादिहीनाय लम्बोदर नमोऽस्तु ते। योगेशाय च योगेभ्यो योगदाय गजानना। सदा शान्तिघनायैव ब्रह्मभूताय ते नमः। किं स्तौमि गणनाथं त्वां सतां ब्रह्मपतिं प्रभो। अतश्च प्रणमामि त्वां येन तुष्टो भव प्रभो। धन्याहं कृतकृत्याहं सफलो मे भवोद्भवात्। धन्यो मे जनको नाथ यया दृष्टो गजाननः। एवं स्तुतवती सा तं भक्तियुक्तेन चेतसा। शास्त्रयुक्ता बभूवाथ बाष्पकण्ठा युधिष्ठिरा। तामुवाच गणाधीशो वरं वृणु यथेप्सितं। दास्यामि चे महालक्ष्मी भक्तिभावेन तोषितः। गजानन उवाच त्वया कृतं च मे स्तोत्रं भुक्तिमुक्तिप्रदं भवेत्। पठतां शृण्वतां देवी नानाकार्यकरं तथा। पुत्रपौत्रादिकं सर्वं लभते स्तोत्रपाठतः। धनधान्यादिसम्भूतं सुखं विन्दति मानवः। श्री सिद्धिलक्ष्मी स्तोत्रम्। ॐ अस्य श्री सिद्धिलक्ष्मी स्तोत्रस्य हिरण्यगर्भ ऋषिः, अनुष्टुप् छन्दः, सिद्धिलक्ष्मीर्देवता। मम समस्त दुःखक्लेश पीडा दारिद्र्य विनाशार्थं सर्वलक्ष्मी प्रसन्नकरणार्थं महाकाली महालक्ष्मी महासरस्वती देवता प्रीत्यर्थं च सिद्धिलक्ष्मी स्तोत्र जपे विनियोगः। ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखां त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजः पुञ्जधरां श्रेष्ठां ध्यायेत् बालकुमारिकाम्। ओंकारलक्ष्मीरूपेण विष्णुर्हृदयमव्ययं विष्णुमानन्दमध्यस्थं ह्रींकारबीजरूपिणी। ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी। ॐ श्रीं दैत्यभक्षरदां शक्तिमालिनी शत्रुमर्दनी तेजः प्रकाशनी देवी वरदा शुभकारिणी। ब्राह्मी च वैष्णवी भद्रा कालिका रक्तसाम्भवी। आकार ब्रह्मरूपेण ओंकारं विष्णुमव्ययं सिद्धिलक्ष्मी परालक्ष्मी लक्षलक्ष्मी नमोऽस्तु ते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपव्यवस्थितं। ओंकार परमानन्दं क्रियते सुखसंपदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। प्रथमे त्र्यम्बका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुन्दरी। पञ्चमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा। सप्तमे च वरारोहा, अष्टमे वरदायिनी, नवमे खड्गत्रिशूला, दशमे देवदेवता, एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्मिका। एतत् स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः, सर्वोपद्रवमुक्तास्ते नात्र कार्या विचारणा। एकमासं द्विमासं वा त्रिमासं च चतुर्थकं, पञ्चमासं च षण्मासं त्रिकालं यः पठेन्नरः। ब्राह्मणाः क्लेशतो दुःख दरिद्रा भयपीडिताः, जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः। अलक्ष्मीर्लभते लक्ष्मी, अपुत्रः पुत्रमुत्तमं, धनं यशस्यमायुष्यं वहिनी चौरभयेषु च, शाकनी भूतवेताल सर्वव्याधिनिपातके, राजद्वारे महाघोरे संग्रामे रिपुसंकटे, सभास्थाने शमशाने च कारागेहारिबन्धने, अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपेन्नरः। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणं, स्तुवन्ति ब्राह्मणा नित्यं दारिद्र्यं न च वर्धते। या श्रीः पद्मवने कदम्बशिखरे राजगृहे कुञ्जरे, श्वेते चाश्वयुते वृषे च युगले यज्ञे च यूपस्थिते, शङ्खे देवकुले नरेन्द्रभवने गङ्गातटे गोकुले, सा श्रीस्तिष्ठतु सर्वदा मम गृहे भूयात् सदा निश्चला। श्रीधनलक्ष्मी स्तोत्रम्। श्रीधनदा उवाच। देवी देवीमुपागम्य नीलकण्ठं मम प्रियं, कृपया पार्वती प्राह शङ्करं करुणाकरं। श्रीदेव्योवाच। ब्रूहि वल्लभ साधूनां दरिद्राणां कुटुम्बिनां, दरिद्रधनलोपाय मञ्जसैव धनप्रदम्। श्रीशिव उवाच। पूजयन् पार्वती वाक्यमिदमाह महेश्वरा, उचितं जगदम्बासि तव भूतानुकम्पया, ससीतं सानुजं रामं साञ्जनेयं सहानुगं, प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमम्। धनदं श्रद्धानानां सद्यः सुलभकारकं, योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्तिकोत्तमैः, धनलाभो भवेदाशु नाशमेति दरिद्रता। भूभवान् सभवां भूत्यै भक्तिकल्पलतां शुभां, प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं। धर्मदे धनदे देवी दानशीले दयाकरे, त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहम्। धरामरप्रिये पुण्ये धन्ये धनदपूजिते, सुधनं धार्मिकं देहि यजमानाय सत्वरम्। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये, शिखी शखमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके, दिव्याम्बरधरे दिव्ये दिव्यमालोपशोभिते, समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते, शरश्चन्द्रमुखे नीले नीलनीरजलोचने, चञ्चीरकचमूचारु श्रीहारकुटिलालके, मत्ते भगवती मातः कलकण्ठरवामृते, हासावलोकनैर्दिव्यैर्भक्तचिन्तापहारिके, रूपलावण्यतारुण्य। कारुण्यगुणभाजने क्वणतकङ्कणमञ्जीरे लसलीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माद्धारे धरालये प्रयच्छ यजमानाय धनं धर्मेकसाधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासौ वन्दिते धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यै ब्राह्मणै पूज्यै पार्वती शिवशङ्करे स्तोत्रं दरिद्रता व्याधि शमनं सुधनप्रदं श्रीकरे शङ्करे श्रीदे प्रसीदमय किङ्करे पार्वतीशप्रसादेन सुरेश किङ्करेदितं श्रद्धया ये पठिष्यन्ति पाठिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः।